ॐ श्रीमते रामानुजाय नमः। श्रीगोदाचतुश्लोकी। नित्याभूषा निगमशिरसां निस्समुत्तुङ्गवार्ता कान्तो यस्याकचविलुलितैः कामुको माल्यरत्नैः सूक्त्या यस्या श्रुतिसुभगह्या सुप्रभाता धरित्री सैषा देवी सकलजननी सिञ्चितान्मापपाङ्गहै। माता चेत्तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखरप्रियतमा श्रीरङ्गधामा यदि ज्ञातारस्तनयास्त्वदुक्तिसरसस्तन्येन संवर्तिताः गोदादेवि कथं त्वमन्यसुलभा साधारणा श्रीरसि। कल्पदौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिशं श्रीधन्विनव्ये पुरे। जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः। आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषोः आनन्दस्य परम्परामनुगुणामारामशैलेशितुः। तद्धोर्मध्यकिरीटकोटिघटितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेदितात्मविभवां गोदामुदारां स्तुमः। सोच्छिष्टमालिकाबन्धरजिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम्। मादृशा किञ्चन त्राणबद्धकङ्कणपाणये विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम्। श्री आण्डाळ் दिव्यतिरुवडिगळे शरणम्। श्री गोदादेवी अष्टोत्तर शतनाम स्तोत्रम्। ध्यानं शतमखमणिनीलाचारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिताभिः स्रग्भिराकृष्णनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजानः। अथ स्तोत्रम्। श्रीरङ्गनायकी गोदा विष्णुचित्तात्मजा सती गोपीवेषधरा देवी भूसुता भोगशालिनी तुलसीकाननोद्भूता श्रीधन्विपुरवासिनी भट्टनाथप्रियकरी श्रीकृष्णहितभोगिनी आमुक्तमाल्यदा बाला रङ्गनाथप्रिया परा विश्वम्भरा कलालाप यतिराजसहोदरी कृष्णानुरक्ता सुभगा सुलभश्रीसुलक्षणा लक्ष्मीप्रियसखी श्यामा दयाञ्चितदृगञ्चला फल्गुन्याविर्भवा रम्या धनुर्मासकृतव्रता चम्पकाशोकपुन्नागा मालती विलसत्कचा आकारत्रयसम्पन्ना नारायणपदाश्रिता श्रीमदष्टाक्षरी मन्त्रराजस्थितमनोरथा मोक्षप्रदाननिपुणा मनुरत्नाधिदेवता ब्रह्मण्यालोकजननी लीलामानुषरूपिणी ब्रह्मज्ञानप्रदा माया सच्चिदानन्दविग्रहा। महापतिव्रता विष्णुर्गुणकीर्तनलोलुपा। प्रपन्नार्तिहरा नित्या वेदसौधविहारिणी श्रीरङ्गनाथमाणिक्यमञ्जरी मञ्जुभाषिणी। पद्मप्रिया पद्महस्ता वेदान्तद्वयबोधिनी सुप्रसन्ना भगवती श्रीजनार्दनदीपिका। सुगन्धावयवा चारुरङ्गमङ्गलदीपिका ध्वजवज्राङ्कुशाब्जाङ्कं मृदुपादलताञ्चिता। तारकाकारनखरा प्रवालं मृदुलाङ्गुली कूर्मोपमेयपादोर्ध्वभागा शोभनपार्ष्णिका। वेदार्थभावतत्त्वज्ञा लोकाराध्याङ्घ्रिपङ्कजा आनन्दबुद्बुदाकार सुगुल्फा परमाणुका। तेजश्रियोज्ज्वला धृतपादाङ्गुलिसुभूषिता मीनकेतनतूणीरचारुजङ्घा विराजिता। कुकुध्वज्जानुयुग्माढ्या स्वर्णरम्भावसक्तिका विशालजगनापीनसुश्रोणीमणिमेखला। आनन्दसागरवर्तगम्भीराम्भोजनाभिका भास्वध्वलित्रिका चारुजगत्पूर्णमहोदरी। नववल्लीरोमराजी सुधाकुम्भायितस्तनी कल्पमालानिभभुजा चन्द्रखण्डनखाञ्चिता। सुप्रवासाङ्गुलीन्यस्तमहारत्नाङ्गुलीयका नवारुणप्रवालाभपाणिदेशसमञ्चिता। कम्बुकण्ठी सुचुबुखा बिम्बोष्टीकुन्ददन्तयुक् कारुण्यरसनिष्यन्दनेत्रद्वयसुशोभिता। मुक्ता शुचिस्मिता चारुचाम्पेयनिभनासिका दर्पणाकारविपुलकपोलद्वितयाञ्चिता। अनन्तार्कप्रकाशोद्यन्मणिताटङ्कशोभिता कोटिसूर्याग्निसङ्कासनानाभूषणभूषिता। सुगन्धवदना शुभ्रो अर्धचन्द्रललाटिका पूर्णचन्द्रानना नीलकुटिलालकशोभिता। सौन्दर्यसीमा विलसत्कस्तूरीतिलकोज्ज्वला धगद्धगायमानोद्यन्मणिसीमन्तभूषणा। जाज्वल्यमानसद्रत्नदिव्यचूडावतंसका सूर्यार्धचन्द्रविलसद्भूषणाञ्चितवेणिका। अत्यर्कानलतेजोधिमणिकञ्चुकधारिणी सद्रत्नाञ्चितविद्योतविद्युत्कुञ्जाभसाटिका। नानामणिगणाकीर्ण हेमाङ्गदसुभूषिता कुङ्कुमागरुकस्तूरी दिव्यचन्दनचर्चिता। स्वोचितौज्ज्वल्यविविधविचित्रमणिहारिणी असङ्ख्येयः सुखस्पर्श सर्वातिशयभूषणा। मल्लिका पारिजातादिदिव्यपुष्पस्रगञ्चिता श्रीरङ्गनिलया पूज्या दिव्यदेशसुशोभिता। इति श्रीगोदाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रम्। देव्यं वाचा देवदेव महादेव त्रिकालज्ञ महेश्वरा करुणाकर देवेशा भक्तानुग्रहकारका। अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः। ईश्वरं वाचा। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्यात् गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां परां तानां निधीनां नित्यदायकं समस्तदेवसंसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि समाहितमनाः शृणु। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः करन्यासः स इत्यादिप्रकीर्तितः। ध्यानं। वन्दे पद्माकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः। सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम्। अनुग्रहप्रदां बुद्धिं अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपवेश्मगतां नन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम्। विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमातः। क्षीरोदसे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये। त्रिकालं यो जपेद्विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोति यत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः। भृगुवारे शतं धीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले। दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः। भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात्। प्रातःकाले पठेन्नित्यं सर्वदुःखोपशान्तये। पठन्तु चिन्तयेद्देवीं सर्वाभरणभूषिताम्। इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। गोदास्तुति। श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्यशरणः शरणं प्रपद्ये। वैदेशिकश्रुतिगिरामपि भूयसीनां वर्णेषु मातिमहिमानहिमादृशां ते इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः। त्वत्प्रेयसश्रवणयोरमृतायमानां तुल्यां त्वदीयमणिनूपुरसिञ्जितानां गोदे त्वमेव जननि त्वदभीष्टवार्हां वाचं प्रसन्नमधुरां मम संविदेहि। कृष्णान्वयेन ददतीं यमुनानुभावं तीर्थैर्यतावदवगाह्य सरस्वतीं ते। गोदे विकस्वरधियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुजः कवीनाम्। अस्मादृशामपकृतौ चिरदीक्षितानाम् आह्नाय देवि दयते यदसौ मुकुन्दः। तन्निश्चितं नियमितस्तव मौलिदाम्ना तन्त्रीनिनादमधुरैश्च गिरां निगुम्फैः। सोणाधरेऽपि कुचयोरपि तुङ्गभद्रा। वाचां प्रवाहनिवहेऽपि सरस्वती त्वम्। अप्राकृतैरपि रसैर्विरजा स्वभावात्। गोदापि देवि कमितुर्ननु नर्मदासि। वल्मीकतस्रवणतो वसुधात्मनस्ते। जातो बभूव समुनिः कविसार्वभौमः। गोदे किमद्भुतमिदं यदमीस्वदन्ते। वक्त्रारविन्दमकरन्दनिभाप्रबन्धाः। भोक्तुं तव प्रियतमं भवतीव गोदे। भक्तिं निजां प्रणयभावनया घृणन्तः। उच्चावचैर्विरहसङ्गमजैरुदन्तैः। शृङ्गारयन्ति हृदयं गुरुवस्त्वदीयाः। मातः समुत्थितवतीमधिविष्णुचित्तम्। विश्वोपजीव्यममृतं वचसा दुहाना। तापच्छदं हिमरुचेरिव मूर्तिमन्यां। सन्तः पयोदिदुहितुः सहजां विदुस्त्वां। तातस्तु ते मधुविदः स्तुतिलेसवः स्यात्। कर्णामृतैस्तुतिसतैरनवाप्तपूर्वम्। त्वन्मौलिगन्धसुभगामुपहृत्य मालां। लेभे महत्तरपदानुगुणं प्रसादम्। दिग्दक्षिणापि परिपक्त्रिमपुण्यलभ्यात्। सर्वोत्तरा भवति देवि तवावतारात्। यत्रैव रङ्गपतिना बहुमानपूर्वं। निद्रालुनापि नियतं निहिताः कटाक्षाः। प्रायेण देवि भवती व्यपदेशयोगात्। गोदावरी जगदिदं पयसा पुनीते। यस्यां समेत्य समयेषु चिरं निवासात्। भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः। नागेशयः सुतनुपक्षिरतः कथं ते। जातः स्वयं वरपतिः पुरुषः पुराणः। एवं विदाः समुचितं प्रणयं भवत्याः। सन्दर्शयन्ति परिहासगिरः सखीनां। त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः। हित्वा भुजान्तरगतामपि वैजयन्तीं। पत्युस्तवेश्वरिमितः प्रतिघातलोला। बर्हातपत्ररुचिमारचयन्ति भृङ्गाः। आमोदवत्यपि सदा हृदयङ्गमापि। रागान्वितापि ललितापि गुणोत्तरापि। मौलिस्रजा तव मुकुन्दकिरीटभासा। गोदे भवत्यधरिता खलु वैजयन्ती। त्वन्मौलिदामनि विभो शिरसा गृहीते स्वच्छन्दकल्पितसपीतिरसप्रमोदाः मञ्जुस्वना मधुलिहो विदधुः स्वयं ते स्वायंवरं कमपि मङ्गलतूर्यघोषम् विश्वासमानरजसा कमलेन नाभौ वक्षस्थले च कमलास्तनचन्दनेन आमोदितोऽपि निगमैर्विपुरङ्घ्रियुग्मे दत्तेन तेन शिरसा तव मौलिमाला चूडापदेन परिगृह्य तवोत्तरीयं मालामपि त्वदलकैरधिवास्य दत्ता प्रायेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमगिरः स्वयमुत्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीयकुटिलालकवासिताभिः धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौलिमाल्यभरसम्भरणेन भूयः इन्दीवरस्रसमिवादधति त्वदीया न्याकेकराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमभिष्टुवन्तः वाचालयन्ति वसुधेरसिकास्त्रिलोकीं न्यूनाधिकत्वसमताविषयैर्विवादैः दूर्वादलप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च तथेन्दिराया आसीदनुज्झितशिखावलकण्ठशोभं माङ्गल्यदं प्रणमतां मधुवैरिगात्रम् अर्च्यं समर्च्य नियमैर्निगमप्रसूनैः नातं त्वया कमलया च समेयिवांसं मातश्चिरं निरविसन्निजमाधिराज्यं मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनिजनेभ्यभिरक्षणार्थं रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवती यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात्। गोदे गुणैरपनयन् प्रणतापराधान् भ्रूक्षेप एव तव भोगरसानुकूलः कर्मानुबन्धिफलधानरतस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मभिदानिधानम् रङ्गे तटिद्गुणवतो रमयैव गोदे। कृष्णाम्बुदस्य घटितां कृपया सुवृष्ट्या धौर्गत्य दुर्विषविनाशसुधानदीं त्वां सन्तः प्रपद्य समयन्त्यचिरेण तापान्। जातापराधमपि मामनुकम्प्य गोदे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्भरतया जननी कुमारम् स्तन्येन वर्धयति दुष्टपयोधरापि सतमकमणिनीलाचारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिताभिस्रग्भरा कृष्णनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजानः। इति विकसितभक्तेरुत्थतां वेङ्कटेशात् बहुगुणरमणीयां वक्ति गोदास्तुतिं यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन्। इति श्रीवेदान्तदेशिकविरचिता गोदास्तुतिः सम्पूर्णम्।